विश्वसमेतु ते विश्वस्य संघानि भेषजाच विश्वसिंहरुमा विश्वभेषजिः गौरण्यमाय सलिलानि तक्षस्येकमनन्तरं श्रीवाग्रोऽकारुषुं विष्णोरश्वस्य वादिनः सुरभिनो महाकरप्रणहायुं पितारिकतामिवोपक्वये दिव्यपरिमलगन्धान् धारयेय श्री नमो नमः योगालङ्कारभूषितम् अभिरुच्यता परसिद्ध्यर्थं हिरण्यगर्भायै नमः दोषवासिन्यै नमः यतोपचा अमराम्बिकायै नमः ओं ह्रीङ्कारयै नमः ओं वाण्यै नमः ओं कल्याण्यै नमः ओं भार्गवी वैष्णवी भवानी अम्बिकायै स्वर्णमण्टपायै नमो नमः ओं ह्रीं स्फुरस्फुरप्रस्फुर घोरघोरतनुरूपा योगिनी योगिनी योगेश्वरी योगभयङ्करी देवी जितेन्द्रियायै नमो नमः सर्वेश्वरी